जय जय ब्रह्म संहिता की जय। ईश्वर परम कृष्ण सच्चिदानंद विग्रह अनाधिराधिर गोविंदम सर्व कारण कारणम चिंतामणि प्रकर सद्मशकल्पवृक्ष लक्षावृतेषु शूरवीरो वीरपालयन्तं लक्ष्मीसहस्रशतसमरं सेव्यमानं गोविन्दम् आदिपुरुषं तमहं भजामि वेणुं कानन्तम् अरविन्ददलायताक्षं वराहवतंसम् असितं बुधसुन्दराङ्गं कन्दर्पकुटिकामनीयविशेषशोभां गोविन्दम् आदिपुरुषं तमहं भजामि आलोलचन्द्रकलशतवनमल्लवंशे रत्नाङ्गदं प्रणयकेलिकलाविलासं श्यामं त्रिभङ्गललितं नियतप्रकाशं गोविन्दम् आदिपुरुषं तमहं भजामि अङ्गानि यस्य सकल इन्द्रियवृत्तिमन्ति पश्यन्ति पान्ति कलयन्ति चिरं जगन्ति आनन्दचिन्मयसदुज्ज्वलविग्रहस्य गोविन्दम् आदिपुरुषं तमहं भजामि अद्वैतमच्युतमनादिमनन्तरूपम् आद्यं पुराणपुरुषं नवयौवनं च वेदेषु दुर्लभम् अदुर्लभम् आत्मभक्तौ गोविन्दम् आदिपुरुषं तमहं भजामि पन्थास्तकोटिशतवत्सरसम्प्रगम्य वायोरथापि मनसमुनिपुङ्गवानां शुभपस्ति यत्प्रपदसीं न विचिन्ततत्ते गोविन्दम् आदिपुरुषं तमहं भजामि एकौपश्यरचियुतं जगदण्डकोटिं यत्शक्तिरस्ति जगदण्डचया जदन्त अण्डान्तरस्थपरमाणुचयान्तरस्तां गोविन्दम् आदिपुरुषं तमहं भजामि यद्भावभावितदीयमनुजस्तथैव सम्प्राप्यरूपमहिमशनजानभूषा शुक्तिर्जमेव निगमप्रथितैस्तुवन्ति गोविन्दम् आदिपुरुषं तमहं भजामि आनन्दचिन्मयरसप्रतिभाविताभिस्ताभिर्ज एव निजरूपतया कलाभि गोलकेव निवसत्यखिलात्मभूता गोविन्दम् आदिपुरुषं तमहं भजामि प्रेमाञ्जनछुरितभक्तिविलोचनेन सन्तः सदैव हृदयेषु विलकयन्ति जं श्यामसुन्दरम् अचिन्त्यगुणस्वरूपं गोविन्दम् आदिपुरुषं तमहं भजामि रामादिमूर्तिषु कलानियमेन तिष्ठन् नानायावतारम् अकरद् भुवनेषु किन्तु कृष्ण स्वयं समभावत् परमपुमञ्जा गोविन्दम् आदिपुरुषं तमहं भजामि यस्य प्रभा प्रभवत् जगदण्डकोटि कोटिशेषवसुधादिविभूतिभिन्नं तद्ब्रह्मनिष्कलम् अनन्तम् अशेषभूतं गोविन्दम् आदिपुरुषं तमहं भजामि
माया हि यस्य जगदण्डशतानि सूते त्रैगुण्य तद्विषयवेदवितायमाना सत्तावलम्बि परसत्त्वविशुद्धसत्तां गोविन्दम् आदिपुरुषं तमहं भजामि आनन्दचिन्मयरसात्मतया मनसो ज प्राणिनां प्रतिफलन् स्मरतामुपेत लीलायितेन भुवनानि जयत्यजस्रां गोविन्दम् आदिपुरुषं तमहं भजामि गोलकनाम्नि निजधाम्नि तले च तस्य देवी महेश हरिधामुषु तेषु तेषु ते ते प्रभवनिचय विहितार्षजेन गोविन्दम् आदिपुरुषं तमहं भजामि सृष्टिस्थितिप्रलयसाधनशक्तिरेखा छायेव यस्य भुवनानि विवर्ति दुर्गा इच्छानुरूपमपि यस्य च चेष्टते सा गोविन्दम् आदिपुरुषं तमहं भजामि क्षीरं यथा दधिविकारविशेषयोगात् संजायते न हि तत् पृथगस्ति हेतः जशम्भुतामपि तथा समोपेति कार्यात् गोविन्दम् आदिपुरुषं तमहं भजामि दीपार्चिते बहि दशान्तरमुपपेत दीपायते विवृतहेतुसमानधर्मा जस्तादृगे बहि च विष्णुतया विभाति गोविन्दम् आदिपुरुषं तमहं भजामि जकारणार्णवजले भजते स्म योगा निद्राम् अनन्तजगदण्डस्वरूपमकूप आधारशक्तिमवलम्ब परां समूर्तिं गोविन्दम् आदिपुरुषं तमहं भजामि यस्यैकनिश्वसितकालमथावलम्ब जीवन्ति लोमविलोच जगदण्डनाथ विष्णुर्महान् सह्यजस्य कलाविशेषा गोविन्दम् आदिपुरुषं तमहं भजामि भास्वान् यथास्म सकलेषु निजेषु तेज श्रियं कियत् प्रकटयत् पिचद्वदत्र ब्रह्म च एष जगदण्डविधानकर्ता गोविन्दम् आदिपुरुषं तमहं भजामि यत्पादपल्लवयुगं विनिधाय कुम्भ दण्डे प्रणामशमय सगणाधिराज विघ्नान् विहन्तमलमस्य जगत्त्रयस्य गोविन्दम् आदिपुरुषं तमहं भजामि अग्निर्मोहि गगनम्बुमरुद्दिशस्य कालस्तथा आत्ममनुषीति जगत्त्रयानि यस्माद्भवन्ति विभवन्ति विशन्ति जंश गोविन्दम् आदिपुरुषं तमहं भजामि यच्चक्षुरेषु शोभिता सकलग्रहाणां राजा समस्तसुरमूर्तिरशेष तेजा यस्याज्ञया भ्रमति संवृतकालचक्र गोविन्दम् आदिपुरुषं तमहं भजामि धर्मोत्पापनिचयश्रुतस्तयपांसि
ब्रह्मादिकीटपतगावदयश्च जीवा यद्धत्तमात्रविभवप्रकटप्रभावा गोविन्दम् आदिपुरुषं तमहं भजामि यस्त्रिंजगोपम् अथवेन्द्रमहर्षकर्म बन्धनरूपं फलभाजनमातनोति कर्माणि निर्दहति किन्तु च भुक्तिभाजां गोविन्दम् आदिपुरुषं तमहं भजामि जं क्रोधकामसहजप्रणयादिभीति वात्सल्यमोहगुरुगौरवशिवभावै शुञ्चिस्ततस्य सदृशं तनुमापुरेते गोविन्दम् आदिपुरुषं तमहं भजामि श्रियकान्त परमपुरुष कल्पतरुः ध्रुमभूमिश्चिन्तामणिगणमयितयममृतं कथागाहनं नाट्यं गमनमपि वंशीप्रियसखी चिदानन्दं ज्योति परमपि तदस्वाद्धम् अपि च सजातराक्षिराब्धि श्रावति शूरविवशसुमहान् निमेषार्धखवा व्रजति नहि यत्रापि समय वाजसेतदीपं तमहमिह गलकमितिजं विधन्तस्ते शान्ताक्षितिविरलचरा कतिपय। जय जय ब्रह्म संहिता की जय। जगत गुरु शिल प्रभुपाद की जय। निताई गौर प्रेमानंद हरि हरि।